సౌందర్యలహరి. ఆదిశంకరాచార్య కైలాసములో ఉన్నటువంటి ఆ పార్వతీ పరమేశ్వరుల దర్శనానికి వెళ్ళారు. అప్పుడు ఆ పరమేశ్వరుడు శంకరాచార్యులకు 5 ఆత్మలింగాలను ప్రసాదించారు. 5 ఆత్మలింగాలు ఇప్పుడు ఆచార్యులు స్థాపించిన 5 పీఠాలలో ఉన్నాయి. అప్పుడే సౌందర్యలహరి స్తోత్రాలని సాక్షాత్తు పార్వతీదేవియే శంకరాచార్యులకు ఇచ్చారు. కానీ నందికేశ్వరుడు అందులోని 59 శ్లోకాలను బలవంతముగా తీసుకుని వెళ్ళిపోయారు. అప్పుడు ఆ జగన్మాత లలితాదేవి ఆదిశంకరాచార్యులని ఆ 59 శ్లోకాలు రచించమని చెప్పారు. అమ్మవారి అనుగ్రహంతో ఆదిశంకరులే ఆ 59 శ్లోకాలను పూర్తి చేశారు. కాలడిలో జన్మించిన శంకరాచార్యులే కైలాసగిరిలోని పరమేశ్వరుడని అందరికీ తెలియాలి. అందుకే అమ్మవారు ఈ లీల చేసిందని పెద్దలు చెబుతారు. లలితాదేవి ఇచ్చిన గ్రంథంలోని మొదటి 41 శ్లోకాలని ఆనందలహరి అని పిలుస్తారు. ఆ తరువాత శంకరాచార్యులు రచించిన 59 శ్లోకాలను సౌందర్యలహరి అని అంటారు. సౌందర్యలహరి మొత్తం 100 శ్లోకాలతో ఉంటుంది. శివశక్త్యా యుక్తో యది భవతి శక్తః ప్రభవితుం న చేదేవం దేవో న ఖలు కుశలః స్పందితుమపి అతస్త్వామారాధ్యాం హరిహర విరించాదిభిరపి ప్రణంతుం స్తోతుం వా కథమకృత పుణ్య ప్రభవతి తనీయాం సంపాంసుం తవ చరణ పంకేరుగభవం విరించి సంచిన్వన్ విరచయతి లోకాన వికలం వహత్యేనం సౌరిః కథమపి సహస్రేణ శిరసాం హరస్సంక్షుద్యైనం భజతి భసితో ధూళన విధిం అవిద్యానామంతస్తిమిరమిహిరద్వీపనగరీ జడానాం చైతన్యస్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణిగుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రామురరిపువరాహస్య భవతి త్వదన్య పాణిభ్యామభయవరదో దైవతగణా త్వమేకా నైవాసి ప్రకటితవరాభీత్యభినయా భయాత్రాతుం దాతుం ఫలమపి చ వాంఛాసమధికం శరణ్యే లోకానాం తవ హి చరణావేవ నిపుణౌ హరిస్త్వామారాధ్యా ప్రణతజన సౌభాగ్యజననీం పురానారీ భూత్వా పురరిపుమపి శోభమనయత్ స్మరోపి త్వాం నత్వా రతినయనలేహ్యేన వపుషా మునీనామప్యంతః ప్రభవతి హి మోహాయ జగతాం ధనుః పౌష్పం మౌర్వీ మధుకరమయీ పంచవిశిఖాః వసంతః సామంతో మలయమరుదాయో ధనరథః తథాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపా మపాంగాత్తే లబ్ధ్వా జగదిదమనంగో విజయతే వనత్కాంచీదామా కరికలభకుంభస్తననతా
परिक्षुण्णा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो उरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्ता मणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम् महीं मूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनो अपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारा सारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः सिंहोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रित्रिवलया त्रिरेखाभिः सार्धं तव शरणकोणा परिणताः त्वदीयं सौन्दर्यं तु हि न गिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदालोक्यौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धा कुचकलशविस्रस्तसिचया हठात् तृप्यत्कांसो विगलितदुकूला युवतयः शीतौषटञ्चाशत् विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः
कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकत्ता काव्यानां भवति महतां भङ्गरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीचरणिभिः दिवं सर्वामुर्वीमरुणिमनिमग्नां स्मरति यः भवत्यस्य त्रस्यद्वनहरिणशालीननयना सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससद्यस्तक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमाप्यासु भ्रमयति रवीन्दुस्तनयुगाम् हिरन्तीमङ्गेभ्यः हिरणनिकुरुम्बामृतरसम् उदित्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलाम् महापद्माटव्यां मुदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानि त्वां दासे मयि वितरदृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुट नीराजितपदम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं सिंहोरपरमपि शङ्खे हृतमभूत् यदेतद्वद्रूपं सकलमरुणाभं त्रिनयनम् कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्पूते धाता हरिरवति रुद्र शपयते तिरस्कुर्वन्ने स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिमनुगृह्णाति च शिवा तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां
तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे हिता हेते सस्वन् मुकुलितकरोत्तं समकुटाः विरिञ्चि सञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंसारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादिक्षण्यक्रमणमसनाद्याहुतिविधिः प्रणामसंवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्याद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत्श्वेलं कबलितवतः कालकलना न सिंहोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेवे नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरधरविस्सीतकिरणः स्मरोऽहं सस्सक्रः तदनु च परामारहरयः अमीहृल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्वरं योनिं लक्ष्मी त्रितयमिदमादौ तव मनोनिधौ यैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जह्वन्तः सुरभिघृतधाराहुतिशतैः
शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतस्येषस्येषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदपि मरुत्वारधिरसे त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम् त्वमेवास्वात्मानं परिणमयितुं विश्वे वपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमलितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोकान्त्या यान्त्या शशिकिरणसारूप्यसरणे विधूतान्तध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्या परिणतिर्यदा दत्ते दोषाद्गुणमखिलमभ्यपय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवत्तं जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महसि क्रोधकलिते दयादाया दृष्टिस्शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपङ्क्तिस्फुरणया स्फुरन्नानारत्नाभरण परिणद्येन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया तवात्मानं मन्ये नवरसमहाताण्डवनतम् उभाभ्यामेताभ्यं मुदय विधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननीमज्जगदिदम्